नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अद्य कश्चन मुख्यः विषयः अस्ति आगमः निगमः इति अत्र विषयः अस्ति। तत्र आध्यात्मिकविषये अस्माकं सामान्यजनानां मनसि ये प्रश्नाः भवन्ति तेषां सर्वेषां प्रश्नानां उत्तरं प्रश्नाः पार्वती प्रश्नान् पृच्छति, तस्य प्रत्युत्तरं शिवः ददाति। तर्हि पार्वत्याः कीदृशप्रश्नाः सन्ति इति चेत् सामान्यजनानां मनसि आध्यात्मिक विषये यादृशप्रश्नाः भवन्ति, यथा अहं किं करोमि, कथं करणीयम्, एतत् सर्वम् एतादृशप्रश्नाः भवन्ति। तादृशप्रश्नाः एव पार्वती प्रश्नान् एव पृच्छति। शिवः तेषां प्रश्नानाम् उत्तरं ददाति। तर्हि पार्वत्याः प्रश्नाः निगमः इति वदामः, शिवस्य उत्तरम् आगमः इति वयं वदामः। आगमः इत्युक्ते शिववक्त्रेभ्यः आगतं। वक्त्रम् इत्युक्ते तत्र किं मुखं, तदेव आगमः इति वदामः। शिववक्त्रेभ्यः आगतम् इति आगमः। गतं च गिरिजाश्रुतौ इत्युक्ते तत्र उत्तरं गिरिजा पार्वत्याः कर्णे उत्तरं पतितं। पार्वत्याः प्रश्नाः निगमः इति वदामः। तर्हि इदानीम् अत्र पार्वती गतं च गिरिजाश्रुतौ। गिरिजा नाम पार्वती, श्रुतौ नाम कर्णौ पतितौ। कर्णौ प्रश्नाः उत्तराणि पतितानि। शिवस्य उत्तराणि पार्वत्याः कर्णौ पतितानि। अवगतं वा भगिनि? आमाम्, इदानीम् अवगतं। ये प्रश्नाः गिरिजा पृष्टवती ते भवन्ति कथं च गिरिजा श्रुतौ इति। गतं च गिरिजा श्रुतौ इत्युक्ते तत्र शिवस्य उत्तरं गिरिजायाः कर्णे पतितम् इति अर्थः। परन्तु गिरिजायाः ये प्रश्नाः सन्ति तेषां निगम इति नाम। शिवस्य उत्तराणि तत्र आगमः। निगम नाम सामान्यतः निगम इति वयं वदामः किम् इति। निगमं किमस्ति इति भवति खलु भगिनि? निगमनं तद् निगमनम् अस्ति। अस्तु, निगमनम् इति भिन्नमस्ति खलु? ओके। तर्हि इदानीं पार्वती पृच्छति साफल्यार्थं किम् आवश्यकम्, आध्यात्मिकजीवने साफल्यार्थं सिद्ध्यर्थं किं किम् अपेक्षितम् इत्युक्ते इत्युक्ते मनुष्यजीवने त्रयः स्तरः सन्ति इति वयं जानीमः। शारीरिकस्तरं, मानसिकस्तरम्, आध्यात्मिकस्तरम् इति वयं जानीमः। प्रत्येकस्मिन् स्तरे साफल्यम् आवश्यकं। तत्र शारीरिकस्तरे अस्माकं कृते अन्नं, जलं, एतत् सर्वम् अपेक्षितं, प्रकाशः, एतत् सर्वम् अपेक्षितमस्ति। मानसिकस्तरे अपि तत्र किमपि ज्ञातुम् अत्र इच्छा भवति।
किमपि पठनार्थं ज्ञानार्थम् इच्छा भवति मानसिकस्तरे। आध्यात्मिकस्तरे तु परमात्मना सह ऐक्यं प्राप्तुम् इच्छा भवति, तदेव अस्माकं जीवनस्य लक्ष्यम् इति कृत्वा त्रिस्तरीयजीवनं, मानवीय अस्तित्वं त्रिस्तरीयं वर्तते। तर्हि प्रत्येकस्मिन् स्तरे साफल्यम् अपेक्षितमस्ति। तत्र शारीरिकस्तरे साफल्यं प्रतिष्ठा इति वयं वदामः। शारीरिकस्तरे प्रतिष्ठा इत्युक्ते तत्र यत्किमपि शारीरिकस्तरे अपेक्षितं तद् लभ्यते, तर्हि प्रतिष्ठा इति वदामः। तर्हि मानसिकस्तरे साफल्यं सर्वज्ञता इति वदामः। अनन्तरम् आध्यात्मिकस्तरे साफल्यं नाम सिद्धिः एव, योगद्वारा सिद्धिः एव साफल्यं। तर्हि मनुष्यजीवने साफल्यं त्रिषु स्तरेषु अपि साफल्यम् अपेक्षितमस्ति। तर्हि इदानीं पार्वती पृच्छति, शिवमुद्दिश्य पृच्छति, हे परमेश्वरः, सिद्ध्यर्थं किं किम् अपेक्षितं, सिद्धिं प्राप्तुं किं किम् अपेक्षितं। सिद्धिः इत्युक्ते आध्यात्मिकस्तरे साफल्यं। तर्हि सामान्यमनुष्यः तत्र केवलं शारीरिकस्तरे साफल्यं प्राप्तुम् इच्छति सामान्यमनुष्यः, परन्तु कश्चन पुरुषः बुद्धिमान् अथवा ज्ञानी अस्ति चेत् मानसिकस्तरे अपि साफल्यं प्राप्तुम् इच्छति, सर्वं ज्ञातुम् इच्छति सः। तस्मिन् मनसि उत्सुकता भवति, ओ एतत् किम् एतत् किम् एतत् किम्, अस्य विषये मम ज्ञानं भवतु इति उत्सुकता भवति। तर्हि मानसिकस्तरे अपि साफल्यं। परन्तु यः भक्तः अस्ति तस्य कृते तु आध्यात्मिकस्तरे साफल्यम् एव बहु मुख्यं वर्तते। सः तु सिद्धिं वाञ्छति। तदर्थं तत्र पार्वती पृच्छति, सिद्धिं प्राप्तुं तत्र गूढरहस्यं किम् अस्ति। तर्हि तत्र शिवः वदति यत् अत्र 7 तत्त्वानि सन्ति, सिद्धिं प्राप्तुं 7 तत्त्वानि सन्ति। सः वदति, परिष्यति इति विश्वासः सिद्धेः प्रथमलक्षणम्। द्वितीयं श्रद्धया युक्तं, तृतीयं गुरुपूजनं, चतुर्थं समताभावं, पञ्चमेन्द्रियनिग्रहं, षष्ठं च प्रमिताहारं, सप्तमं नैव विद्यते इति। फलिष्यति इति विश्वासः सिद्धेः प्रथमलक्षणं। द्वितीयं श्रद्धया युक्तं, तृतीयं गुरुपूजनं, चतुर्थं समताभावं, पञ्चमेन्द्रियनिग्रहं, षष्ठं च प्रमिताहारं, सप्तमं नैव विद्यते इति सः वदति। तर्हि प्रथमं लक्षणम् अस्ति फलिष्यति इति विश्वासः। किं नैव विद्यते means doesn't exist, right? आमां, सप्तमं नैव विद्यते। प्रथमं लक्षणमस्ति फलिष्यति इति विश्वासः। मम लक्ष्ये अहं सफला भवामि। पुनः वदतु, अहं क्रमेण वदामि। तर्हि फलिष्यति इति विश्वासः इति प्रथमं लक्षणं। मम लक्ष्ये अहम् एतादृशमनसि दृढविश्वासः भवेत् यत् यः मार्गः अस्ति मम पुरतः तस्मिन् अहं साफल्यं प्राप्नोमि इति दृढविश्वासः अपेक्षितः अस्ति। इत्युक्ते आध्यात्मिकजीवने सर्वदा मनुष्याणां भ्रमः कुत्र भवति इति चेत् प्रथमतया आध्यात्मिकजीवनम् अस्ति इति न जानन्ति। यदि जानन्ति तदापि तत्र भ्रमः भवति, अयं मार्गः वा अयं मार्गः वा अयं मार्गः वा, किञ्चित् एतत् किञ्चित् तत् किञ्चित् तत् इति वयं कुर्मः चेत् कदापि साफल्यं न भवेत्। यतोहि मार्गः सम्यक् वा न वा इति प्रथमतया ज्ञातव्यं। मार्गः सम्यक् अस्ति, उचितः अस्ति, तर्कपूर्णः अस्ति, एतत् सर्वं वयं जानीमः चेत् तदानीं तस्मिन् मार्गे
तीव्रतया गन्तव्यं, तत्र विश्वासः भवेत्, तीव्रविश्वासः भवेत्। यदि विश्वासः नास्ति तर्हि तत्र समयस्य व्ययः एव। किञ्चित् एतत् कुर्मः, किञ्चित् तत् कुर्मः इति एवं रीत्या कुर्मः चेत् तर्हि कुत्रापि न गच्छामः। अतः यद् अस्माकं पुरतः लक्ष्यम् अस्ति तत्र दृढविश्वासः अपेक्षितः अस्ति। तदानीमेव तत्र मनसि सामर्थ्यं भवति अग्रे गन्तुं। यदि मनसि तादृशदृढविश्वासः नास्ति तदानीम् अग्रे गन्तुं सामर्थ्यमपि न भवति, साफल्यमपि न लभ्यते। तर्हि अन्ते सामर्थ्यं कदा आयाति इति चेत् विश्वासः भवेत्, अस्मिन् अहं साफल्यं प्राप्नोमि इति विश्वासः यदा भवति तदानीं सामर्थ्यमपि आयाति, तदानीं परमात्मा सामर्थ्यमपि ददाति। तर्हि अत्र शिवः वदति यद् किमपि कर्तुम् इच्छति परन्तु बान्धवाः, मित्राणि अथवा शत्रवः भवान् एतत् करोतु इति तेन इच्छन्ति, तत्र विघ्नान् स्थापयन्ति। यतोहि तेषां तु आध्यात्मिकजीवने रुचिः नास्ति। तर्हि यदि तत्र अस्माकं समीपे ये बान्धवाः सन्ति, यानि मित्राणि सन्ति, ते विघ्नान् स्थापयन्ति, तर्हि अस्माभिः किं कर्तव्यम्? अयं तु मुख्यविषयः अस्ति, अस्माकं सर्वेषां कृते अस्ति एतादृशविषयः। तर्हि अत्र अस्मासु सामर्थ्यं भवेत् संघर्षार्थं। यद्यपि तत्र मोहवस्तूनि बहूनि सन्ति, तत्र मनुष्येषु अपि मोहः भवितुमर्हति, तर्हि एतादृशवस्तूनि बहूनि सन्ति, तथापि मयि यदा दृढविश्वासः अस्ति तदानीं मयि सामर्थ्यमपि आयाति, सङ्घर्षं कर्तुं सामर्थ्यम् आयाति। तर्हि तदानीम् अहं जानामि मया किं कर्तव्यम्, एतत् कर्तव्यं वा तत् कर्तव्यं वा इति तत्र दृढविश्वासः भवति। इत्युक्ते मम बान्धवाः न इच्छन्ति इति कृत्वा अहं न करोमि इति यदा अस्ति तदानीं तत्र मनसि दृढविश्वासः नास्ति इत्येव अर्थः अस्ति। मनसि दृढविश्वासः यदि भवति तदानीं सङ्घर्षार्थं सामर्थ्यमपि आयाति। अतः प्रथमलक्षणमस्ति फलिष्यति इति विश्वासः। I must be successful in my mission is the first secret of success. द्वितीयं लक्षणं किम् इति चेत् श्रद्धया युक्तं। श्रद्धा इति द्वितीयं लक्षणं। तर्हि अत्र अन्यत् अपि वक्तव्यं। यदा फलिष्यति इति विश्वासः अस्ति इत्युक्ते मनसि अहं सफली भवामि इति दृढविश्वासः। अपि च अत्र अन्यत् अपि एकं वक्तव्यं यत् तत्र मनुष्येषु संस्काराः भवन्ति, तदनुगुणं तेषां व्यवहारः भवति, तदनुगुणं तेषां कुत्रचित् साफल्यं लभ्यते, कुत्रचित् साफल्यं न लभ्यते। इत्युक्ते कश्चन पुरुषः तस्य संस्काराः तथा सन्ति यद् यत्र कुत्रापि सः गच्छति कुत्रापि साफल्यं न लभ्यते सामान्यलौकिकविषयेषु। परन्तु तादृशपुरुषस्य कृते अपि एतानि तत्त्वानि, साफल्यस्य एतानि तत्त्वानि तादृशपुरुषस्य कृते अपि एतानि सन्ति। तादृशपुरुषः अपि यस्य अन्यत्र कुत्रापि साफल्यं न लब्धं, सः अपि अत्र आध्यात्मिकजीवने प्रयासं कर्तुम् अवश्यं शक्नोति। यस्य शरीरं वर्तते, मनः वर्तते, सः तु आध्यात्मिकजीवने अवश्यं प्रयासं कर्तुं शक्नोति। तर्हि अत्र द्वितीयं लक्षणम् अस्ति श्रद्धया युक्तं। तर्हि यद् मया क्रियते तस्मिन् मम श्रद्धा, तं विषयं प्रति मम श्रद्धा भवेत्। तर्हि श्रद्धा इति तादृशशब्दः अस्ति यस्य अन्यासु भाषासु तत्र समानार्थकः शब्दः न लभ्यते। केवलं संस्कृतभाषायां श्रद्धा इति शब्दः अस्ति। श्रद्धा नाम सत्, सत्यं तस्मिन् धीयते, सत् सत्यं तस्मिन् धीयते इति श्रद्धा। तर्हि मम जीवनस्य यद् लक्ष्यम् अस्ति तद् सत्यम् अस्ति, अपरिणामी अस्ति, तस्य कदापि परिणामः न भवति, अन्तिमसत्यं वर्तते इति एतादृशबोधः यः अस्ति तदेव श्रत्
इति वदामः। सत् इति भावनायाम् अस्माभिः प्रतिष्ठितं भवेत्, तदानीं श्रद्धा इति वयं वदामः। इदानीम् अत्र श्रद्धा अपि च श्राद्ध अनयोः कश्चन सम्बन्धः अस्ति। श्रद्धया यत् दीयते, यद् वस्तु दीयते तदेव श्राद्धः इति वयं वदामः। श्रद्धया दीयते इत्यर्थे श्राद्धम् इति वदामः। इत्युक्ते तत्र पुरोहितः किमपि वदति, अस्यां दिशि अन्नं स्थापयतु, अन्नपिण्डं स्थापयतु अथवा यत्किमपि वदति, तर्हि तदानीं तत्र तादृशपुरुषे इच्छा नास्ति चेदपि तत्र पुरोहितः वदति इति कृत्वा सः ददाति, तत्र स्थापयति, परन्तु सः न जानाति किमर्थं ददाति, किमपि न जानाति, तस्य श्रद्धा अपि नास्ति, केवलं पुरोहितः वदति इति कृत्वा सः ददाति, तर्हि तत्तु श्राद्धम् इति न वदामः। श्राद्धं नाम श्रद्धया दीयते इति श्राद्धं। तर्हि कोऽपि बालकः अस्ति, सः तु वैद्यः भवामि इति तस्मिन् इच्छा वर्तते, तदर्थम् अहं पठामि, वैद्यशिक्षणम् अहं प्राप्नोमि इति इच्छा वर्तते। परन्तु तस्य पिता किम् इच्छति इति चेत् सः तु इंजिनियर् भवतु इति पितुः इच्छा। तर्हि पितुः इच्छागुणं सः इंजिनियरिङ्ग् पठति, परन्तु इंजिनियरिङ्ग् इति विषयं प्रति तस्य बालकस्य श्रद्धा नास्ति, केवलं मेडिकल् वैद्यस्य विषये तस्य श्रद्धा अस्ति। तर्हि एवं चेत् सः बालकः कदापि सम्यक् इंजिनियर् न भवति। किमर्थम् इति चेत् श्रद्धाविहीनः अस्ति। अतः यः विषयः अस्ति अस्माकं पुरतः तं विषयं प्रति श्रद्धा भवेत्। तर्हि मम जीवनस्य लक्ष्यं किम् इति यः विषयः अस्ति, सः विषयः सत्यं वर्तते, अपरिणामी वर्तते इति श्रद्धा भवेत्। तर्हि शिवः वदति पार्वतीं प्रति, द्वितीयं श्रद्धया युक्तं, तदनन्तरं तृतीयं गुरुपूजनं। तर्हि तत्र अन्यत् एकं वक्तव्यं श्रद्धा इति विषये, क्षम्यतां। तत्र यस्मिन् सत्यं वर्तते तद् श्रत्, अपि च सत् प्रति गमनं तदेव श्रद्धा। दा इत्युक्ते तत्र गमनं, सत् प्रति गमनं श्रद्धा इत्युक्ते परमसत्यं यदस्ति तदेव मम जीवनस्य लक्ष्यं, मम गमनं, तस्यां दिशि मम गमनम् एव श्रद्धा। तर्हि श्रद्धा इत्युक्ते मम जीवनस्य लक्ष्यं, तत् परमतत्त्वं यद् वर्तते, सत्यं वर्तते, तस्यां दिशि मम गमनं यदा भवति तदानीं श्रद्धा इति वदामः। तृतीयमस्ति गुरुपूजनं। तर्हि गुरुं प्रति तत्र आदरः भवेत्। तर्हि गुरुः कः? अत्र जगति वयं यं कमपि दृष्ट्वा अयं गुरुः इति वयं वदामः, परन्तु गुरुः नाम कः? तत्र गुरुः इत्यत्र भागद्वयं वर्तते, गु अनन्तरं रु। गु नाम अन्धकारः, रु नाम तादृशसत्ता या अन्धकारं निवारयति। तर्हि तादृशसत्तायाः नाम अस्ति रु। तर्हि गु रु नाम यः अन्धकारं निवारयति स एव गुरुः। तर्हि परमात्मा आध्यात्मिकरहस्यं परमात्मा एव जानाति, तस्य रहस्यं सः एव जानाति, अन्य कोऽपि न जानाति। तस्य रहस्यं सः एव जानाति। यदा परमात्मा स्वस्य रहस्यं तत्र शारीरिकरूपेण यः मनुष्यः अस्ति तं प्रति वदति, तदानीं तादृशमाध्यमं यद्वर्तते तद्वारा परमात्मा अन्धकारं निवारयति, साधकस्य जीवने अन्धकारं निवारयति,
तादृशसत्ता एव गुरुः इति वयं वदामः। ब्रह्मैव गुरुः न अपरः, ब्रह्मैव गुरुः न अपरः इति किमर्थं वदामः इति चेत् यतोहि सः एव स्वस्य रहस्यं जानाति, अन्य कोऽपि न जानाति। अतः स्वस्य रहस्यं यदि शारीरिकमाध्यमेन कश्चन अस्ति तं प्रति परमात्मा वदति, तर्हि तादृश शारीरिकमाध्यम् अस्माकं कृते गुरुः भवितुम् अर्हति, यतोहि सः स्वयं परमात्मनः तत्र रहस्यं प्राप्तवान्। तर्हि गुरुपूजनम् इत्युक्ते गुरुं प्रति तत्र गुरुं प्रति अपि श्रद्धा भवेत्, तत्र गुरुं प्रति आदरः भवेत्। यः पाठयति तं प्रति आदरः भवेत्। तर्हि चतुर्थं लक्षणम् अस्ति समताभावः। समताभावः नाम स्थितप्रज्ञता। तर्हि अत्र यः परमात्मा वर्तते तर्हि सः एव जगतः निर्माणं करोति, सः एव पालयति, सः एव अन्ते तस्मिन्नेव अन्ते सर्वं लयमपि प्राप्नोति। अतः एव परमात्मा गाड् इति वदामः। गाड् इत्युक्ते जी इत्युक्ते जनरेटर्, ओ इत्युक्ते आपरेटर्, डी इत्युक्ते डिस्ट्रायर्, रैट्। सः एव सर्वं निर्माति, सः एव सर्वस्य पालनं पोषणमपि करोति, सर्वं तस्मिन्नेव सर्वं लयं प्राप्नोति। तर्हि अत्र लयम् इति वयं वदामः चेत् तत्र नाशः इति अर्थः नास्ति। अत्र लयम् इत्युक्ते अत्र परमात्मनः समीपं गमनं। तर्हि तदेव तत्र गाड् इति वयं वदामः। तर्हि अस्मिन् समताभावः इत्युक्ते किम् इत्युक्ते अस्मिन् जगति कोऽपि तत्र हीनमान्यता अथवा किमस्ति इन्फीरियारिटि काम्प्लेक्स् सुपीरियारिटि काम्प्लेक्स् इति वदामः खलु। तत्र कोऽपि नीचः नास्ति, कोऽपि तत्र उच्चः नास्ति। इत्युक्ते सर्वे समानाः, सर्वे परमात्मनः सन्तानः। तर्हि अत्र मम सम्बन्धः अन्येन मनुष्येन सह मम सम्बन्धः भ्रातृत्वं भवेत्। तत्र भ्रातृत्वं भवेत्, फ्रेटर्नल् बाण्ड् भवेत्। there is a universal tie of brotherhood. सर्वस्य तत्र स्रोतः, सर्वेषां स्रोतः समानः, परमात्मा एव स्रोतः, तस्मात् एव सर्वम् आविर्भूतं। तर्हि महामान्यता अथवा हीनमान्यता इति न भवेत्। साधकस्य मनसि महामान्यता सुपीरियारिटि काम्प्लेक्स्, हीनमान्यता इन्फीरियारिटि काम्प्लेक्स् न भवेत्। सर्वे तत्र अस्माकं ब्रदर्स् एण्ड् सिस्टर्स्, सर्वे तथा इत्युक्ते सर्वे अस्माकम् अनुजाः अग्रजाः इति तथा भावः भवेत्, भ्रातृत्वं भवेत्। तर्हि अन्यं प्रति अस्माकं मनसि घृणा कदापि न भवेत्। कोऽपि पुरुषः पापी वा भवतु, पुण्यवान् वा भवतु, नीचः वा भवतु, अधः पतितः वा भवतु, परन्तु तत्र तं प्रति घृणा न कर्तव्या। अस्मासु तादृश अधिकारः नास्ति। घृणां कर्तुम् अस्माकम् अधिकारः नास्ति। अस्मिन् प्रपञ्चे कोऽपि घृण्यः नास्ति। किमर्थं चेत् सर्वे परमात्मनः सन्तानः, सर्वे तु स्वस्य स्वस्य संस्कारानुगुणं कार्यं कुर्वन्ति। सृष्टिचक्रे सर्वे गच्छन्तः सन्ति खलु। तर्हि किमपि कोऽपि करोति चेत् तत्र स्वस्य संस्कारानुगुणं सः करोति, तस्य स्वस्य सङ्घर्षः वर्तते। तर्हि अस्मासु तादृश अधिकारः नास्ति यद् सः पुरुषः घृण्यः वर्तते अथवा तं प्रति घृणा वर्तते मम मनसि इति तादृशं कदापि न भवेत्।
समताभावः कदा आयाति इति चेत् यदा कोऽपि पुरुषः साधनां करोति तदा एव समताभावः आगन्तुं शक्नोति, नो चेत् न। केवलं समताभावः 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 इति दशवारं वदामः चेत् समताभावः न आयाति। समताभावः कदा आयाति? यदा कोऽपि तत्र उपविश्य साधनां करोति, परमात्मनः चिन्तनं करोति, तत्र चिन्तनं कृत्वा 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 मनसि एतादृशभावः समताभावः आयाति, तर्हि तत्र सम्बन्धः न केवलम् अन्येन मनुष्येन सह मम सम्बन्धः, अथवा अपि च अन्यः प्राणिः यः वर्तते तेन सह अपि मम सम्बन्धः वर्तते। अत्र अस्मिन् जगति यः कोऽपि प्राणी भवतु नाम तेन सह मम सम्बन्धः वर्तते इति सर्वं समाना दृष्टिः भवेत्। तादृशसमाना समादृष्टिः कदा भवति इति चेत् साधनया एव भवति, साधनया एव लभ्यते। तर्हि प्रथमं लक्षणम् आसीत् फलिष्यति इति विश्वासः, द्वितीयं लक्षणमस्ति श्रद्धा, तृतीयं लक्षणमस्ति गुरुपूजनं, चतुर्थम् अस्ति समताभावः, पञ्चममस्ति इन्द्रियनिग्रहः। तर्हि इन्द्रियनिग्रहः इत्युक्ते तत्र नियन्त्रणं भवेत्, अस्माकं कर्मेन्द्रियाणां ज्ञानेन्द्रियाणां सम्यक्तया मनसः च सम्यक्तया नियन्त्रणं भवेत्, संयमः भवेत्। तर्हि यत्किमपि अहं पश्यामि तत् साधुः भवेत्, यत्किमपि अहं शृणोमि तद् साधुः भवेत्, यत्किमपि अहं खादामि तत् साधुः भवेत्, यत्किमपि अहं वदामि तत् साधुः भवेत्, अस्माकं मनसि अपि साधुचिन्तनं भवेत्। एवं कुर्मः चेत् तदानीं समग्रतया नियन्त्रणम् आयाति, इन्द्रियाणां निग्रहः अपि भवति। तर्हि पञ्चमम् अस्ति इन्द्रियनिग्रहः, सेल्फ् रेस्ट्रेण्ट्, सर्वात्मकः संयमः अपेक्षितः, ऑलराउंड restraint is required, तदेव इन्द्रियनिग्रहः इति वदामः। अनन्तरं प्रमिताहारः, अत्र षष्ठञ्च प्रमिताहारः। प्रमिताहारः परिमिताहारः इति न, अत्र प्रमिताहारः इति भिन्नविषयः, परिमिताहारः इति भिन्नविषयः। परिमिताहारः इत्युक्ते लिमिटेड् क्वाण्टिटी आफ् मील्स्, measured meals is परिमिताहारः। अत्र परिमिताहारः इति शिवेन नोक्तं, शिवेन प्रमिताहारः इति उक्तं। प्रमिताहारः इत्युक्ते सन्तुलितं भोजनं, अस्माकं शरीरस्य कृते भोजनम् अपेक्षितं, भोजनम्, अन्नं, जलम् एतत् सर्वम् अपेक्षितम् अस्ति। तत्र शरीरस्य प्रभावः मनसि अपि भवति इति वयं जानीमः। यत्किमपि भोजनं वयं कुर्मः तस्य प्रभावः अस्माकं कोशेषु भवति, तर्हि कोशात् प्रभावः मनसि अपि भवति। अतः यत्किमपि वयं भोजनं कुर्मः तद् प्रमिताहारः भवेत्, बेलेन्स्ड् भवेत्, इत्युक्ते सात्विक आहारः भवेत्। इदानीम् अहं दुग्धं पिबामि, दुग्धं पीत्वा अहं वक्तुं न शक्नोमि प्रमिताहारः इति, प्रमिताहारः नास्ति तत्। प्रमिताहारः इत्युक्ते यद् अस्माकं शरीरस्य कृते, मनसः कृते सम्यक् अस्ति, उचितम् अस्ति। यद् हानिकरम् अस्ति शरीरस्य कृते, मनसः कृते, तत्तु सात्विकाहारः न भवितुम् अर्हति, प्रमिताहारः न भवितुम् अर्हति। अतः स्वल्पमेव खादनीयम् इति नास्ति, यावत् अपेक्षितं तावत् खादितुं शक्नुमः, परन्तु यद् वयं खादामः तद् पुष्टिकरं भवेत्, तदानीं प्रमिताहारः इति वदामः। अतिभोजनं रोगमूलम्, आयुक्षयकरं, तस्मात् अतिभोजनं परिहरेत्। अतिभोजनं प्रमिताहारः इत्युक्ते तत्र स्वल्पभोजनमपि नास्ति, अतिभोजनमपि नास्ति, सन्तुलितं भोजनं, पुष्टिकरं भोजनं, आरोग्यदायकं भोजनं,
तर्हि अतिभोजनं न करणीयम् अतिभोजनं कुर्मः चेत् रोगः आयाति आयुः अपि नश्यति तस्मात् अतिभोजनं परिहरेत् अतिभोजनं न करणीयम् इति अत्र षष्ठं च प्रमिताहारं सप्तमं नैव विद्यते तत्र शिवः वदति इदानीम् अस्तु मया सप्ततत्त्वानि सन्ति इति मया उक्तं परन्तु वस्तुतः तत्र सप्तमस्य आवश्यकता एव नास्ति तत्र सप्तमस्य आवश्यकता एव नास्ति सप्तमं नैव विद्यते सप्तमं नास्ति एव षट् सन्ति तेषां पालनं कुर्मः चेत् तत्र साफल्यं लभ्यते एव अतः सप्तमस्य आवश्यकता नास्ति इति सः वदति किमर्थं सप्तमं नैव विद्यते इति वदति इति चेत् तर्हि यद् पूर्वम् उक्तं षट् तत्त्वानि तानि एव पर्याप्तानि अतः सप्तमं नैव विद्यते इति सः वदति इति अत्र अस्ति अत्र तस्मिन् सन्दर्भे एकं किञ्चित् इतोपि वदामि ततः अग्रे इदानीं साफल्यस्य सिद्धिं प्राप्तुं तत्त्वानि कानि इति उक्तानि उत्तराणि अपि दत्तानि शिवेन तर्हि इदानीम् अग्रिमप्रश्नः अस्ति पार्वत्याः जनाः सर्वत्र तीर्थस्थलं गच्छन्ति इदं तीर्थम् इतः ततः भ्रमन्ति जनाः तर्हि श्रेष्ठतीर्थं किम् अस्ति इति पार्वती पृच्छति तत्र श्रेष्ठतीर्थं किमपि अस्ति वा तत्र भारतदेशे एव इति न सर्वत्र जनाः इतः ततः गच्छन्ति ओ तीर्थस्थलम् इति तर्हि श्रेष्ठतीर्थस्थलं किम् अस्ति इति पार्वती पृच्छति तर्हि शिवस्य उत्तरं किम् अस्ति इदं तीर्थं भ्रमन्ति तामसाः जनाः आत्मतीर्थं न जानन्ति कथं मोक्षः वरानने इदं तीर्थम् इति भ्रमन्ति तामसाः जनाः आत्मतीर्थं न जानन्ति कथं मोक्षः वरानने इति वयम् अवगन्तुं शक्नुमः अपि च अन्यत् अपि अस्ति आत्मस्थितं शिवं त्यक्त्वा बहिस्थं यः समर्चयेत् हस्तस्थं पिण्डम् उत्सृज्य भ्रमते जीविताशया इत्युक्ते आत्मनि एव स्थितः अस्ति शिवः तं त्यक्त्वा बहिः गत्वा पूजां कुर्वन्ति अर्चनां कुर्वन्ति इतः ततः भ्रमन्ति हस्ते एव अस्ति हस्ते एव अन्नम् अस्ति परन्तु इतः ततः भ्रमन्ति अन्नार्थम् इति चिन्तयतु एवम् अस्मासु एव अस्माकम् आत्मनि परमात्मा वर्तते तर्हि अन्तः न गच्छामः बहिः एव वयं भ्रमन्तः स्मः तत्तु अस्माकं भ्रमः अस्ति आत्मतीर्थं न जानन्ति अतः एव इतः ततः जनाः भ्रमन्ति इति अस्ति इति शिवस्य उत्तरमस्ति इति तदपि प्रासङ्गिकम् इति कृत्वा मया उक्तम् ओके तर्हि इदानीं कोऽपि प्रश्नः अस्ति वा अग्रे गच्छामः वा नमस्ते भगिनि नमस्कारः तत्र यद् भवती उक्तवती इन्द्रियनिग्रहः तत्र किं करणीयं साधना एव खलु इन्द्रियनिग्रहम् इत्युक्ते अत्र योगनिष्ठजीवने यत्किमपि वयं कुर्मः तेन इन्द्रियनिग्रहः भवति खलु यमनियमानां पालनं यदा कुर्मः तदानीम् इन्द्रियनिग्रहः भवति सत्यस्य पालनम् अहिंसा तदनन्तरं अपरिग्रहः एतत् सर्वम् अस्ति खलु शौचः एतत् सर्वं वयम् एतेषां सर्वेषां पालनं कुर्मः उपवासः एतेषां वयं पालनं कुर्मः चेत् इन्द्रियनिग्रहः अवश्यम् आयाति अपि च साधना अपि अस्ति साधना अङ्गानि एतेषां सर्वेषां पालनेन सर्वात्मकतया इन्द्रियनिग्रहः अवश्यं भवति ओके अस्तु तर्हि इति प्रसङ्गे कुत्र अस्ति भगिनि एकस्मिन् शिवसंहितायाम् अस्ति भगिनि शिवसंहितायाम् अस्ति तत्र शिवस्य प्रश्नः पार्वत्याः प्रश्नः शिवस्य उत्तराणि इति शिवसंहितायाम् अस्ति अस्तु तर्हि
अस्तु, तर्हि इदानीम् अस्माकं करपत्रं प्रति गच्छामः। अस्मिन् जगति मनुष्याः कथं जीवेयुः इति विषयः अस्ति। तर्हि अत्र किं वक्तव्यम् इति चेत् मनुष्येषु स्वतन्त्र इच्छा वर्तते, अतः वयं मानवतां प्रति गन्तुं शक्नुमः अथवा पशुजीवनस्य पालनं कर्तुं शक्नुमः। तर्हि प्रकृतेः तत्र डिज़ैन् कथम् अस्ति इति चेत् 6 12पर्यन्तं सा नित्यनिवृत्ता अस्ति। सापि इच्छति यद् वयम् अग्रे गच्छामः इति सापि इच्छति। 10 12पर्यन्तं गमनं भवेत् इति तस्यापि इच्छा वर्तते। इति कृत्वा एव सत्त्वगुणस्य प्राधान्यं वर्तते। प्रतिसञ्चरधारायां सत्त्वगुणस्य प्राधान्यं वर्तते। तर्हि मनुष्येषु स्वतन्त्र इच्छा वर्तते। यद्यपि प्रकृतिः इच्छति यद् अस्माकम् अग्रगतिः भवतु इति कृत्वा सत्त्वगुणस्य प्राधान्यमपि सा ददाति, तथापि इतोपि वयं बन्धने स्मः। इतोपि सम्पूर्णतया मुक्तः न स्मः। इतोपि बन्धने स्मः। इतोपि बन्धनात् मुक्तिः प्राप्तव्या। तदर्थम् अस्माभिः प्रयासः करणीयः। तदानीमेव बन्धनात् मुक्तिः भवति। तदर्थम् अस्माभिः प्रयासः क्रियते चेत् अग्रगतिः भवति। तर्हि अस्माकं मनः सूक्ष्मं भवति, सूक्ष्मं प्रति गच्छति। परन्तु तदर्थं प्रयासं न कुर्मः, तदानीं मनः स्थूलं भवति, अधोगतिः भवति खलु इति वयं जानीमः। तर्हि प्रकृतेः प्रभावः वस्तुतः मनुष्येषु पशूनाम् अपेक्षया प्रभावः न्यूनः अस्ति, परन्तु सम्पूर्णतया वयं विमुक्तः न स्मः। इतोपि प्रकृतेः प्रभावः अस्ति। तर्हि अग्रगतिः प्राप्तव्या चेत् किं करणीया इति चेत् एकं तु अस्माकं चैतन्यस्य प्रतिबिम्बस्य विस्तारार्थं साधना करणीया। द्वितीयं तु प्रकृतेः नियमानां पालनं करणीयं। प्रकृतिः इच्छति अस्माकम् अग्रगतिः भवतु, तदनुगुणम् अस्माकं व्यवहारः भवेत्। इत्युक्ते उदाहरणार्थम् अहं सात्विक आहारं न स्वीकरोमि, अहं तामसिक आहारम् एव स्वीकरोमि इति चेत् अस्माकं शरीरस्य हानिः भवति। शरीरस्य हानिः भवति चेत् मनः अपि अधः पतति चेत् तर्हि अधोगतिः एव भवति। तर्हि तदानीं प्रकृतेः नियमस्य पालनं न जातं। तर्हि तत्र कोऽपि पुरुषः सात्विक आहारं न स्वीकरोति, तथापि साधनां करोति इति चिन्तयतु। तदानीम् अग्रगतिः अपि न भवति। यदा तत्र साधनायामपि मनः लग्नं न भवति, यतोहि तदनुगुणं वातावरणं नास्ति। मनसः कृते सम्यक् वातावरणं भवेत्। वातावरणं नास्ति, अहं यत्किमपि खादामि, प्रकृतेः नियमानां भङ्गं करोमि, मम अग्रगतिः भवति वा इति चेत् न। तत्र इदानीम् अस्माकं हस्ते विवक्षा अस्ति यद् अहं विद्यामायायाः सहायं स्वीकरोमि वा अथवा अविद्यामायायाः सहायं स्वीकरोमि वा इति मम हस्ते एव अस्ति। विद्यामायायाः सहायं स्वीकरोमि चेत् तदानीं प्रकृतेः नियमानां पालनं भवति, साधना अपि भवति चैतन्यस्य प्रतिबिम्बस्य विस्तारार्थं। तर्हि तत्र वैराग्यं विवेकः अपि भवति। तर्हि लोके वसामः, परन्तु लोके यानि वस्तूनि सन्ति तैः वयं रञ्जिताः न भवामः। अपि विवेकः अपि अस्ति अस्माकं। किम् उचितं किम् अनुचितम् इति निर्णयार्थं विवेकः अस्ति, वैराग्यमपि अस्ति। तानि उत्तमकर्माणि सन्ति विद्यामायायाः साहाय्यं। परन्तु कोऽपि पुरुषः विद्यामायायाः साहाय्यं स्वीकर्तुं न इच्छति। अहं मम इच्छा अनुगुणं व्यवहरोमि। तर्हि तत्र किं भवति इति चेत् अविद्यामायायाः साहाय्यं भवति। तत्र कामक्रोधः लोभमोह षड्रिपवः अष्टपाशाः, तेषां साहाय्यं भवति, तेषां प्राधान्यं भवति। तदानीं मनः स्थूलं भवति चेत् अधोगतिः भवति। चैतन्यस्य विस्तारः अपि न भवति, चैतन्यस्य प्रतिबिम्बस्य विस्तारः न भवति, प्रकृतेः नियमानां भङ्गः भवति। अतः प्रकृतेः बन्धने इतोपि अधिकं बन्धनं भवति। प्रकृतिः बन्धनात् मुक्तिं दातुम् इच्छति प्रतिसञ्चरधारायां, परन्तु तदनुगुणं वयं व्यवहारं न कुर्मः चेत् इतोपि अधिकं बन्धनं भवति। अधिकं बन्धनं भवति चेत् अधोगतिः एव भवति। तर्हि अस्माकं हस्ते स्वतन्त्र इच्छा वर्तते।
तत्र सूक्ष्मं प्रति अहं गन्तुम् इच्छामि वा स्थूलं प्रति गन्तुम् इच्छामि वा, तर्हि माया तु एका एव, माया तु एका एव। प्रतिसञ्चारधारायां दशवादने विद्यामाया अपि वर्तते, अविद्यामाया अपि वर्तते। विद्यामायायाः सहायं स्वीकुर्मः चेत् अग्रगतिः भवति, अविद्यामायायाः सहायं स्वीकुर्मः चेत् स्थूलं प्रति गमनं भवति। तर्हि अत्र विद्यामायायाः सहायं ये जनाः स्वीकुर्वन्ति तेषां तत्र अग्रगतिः भवति। ते साधनामपि कुर्वन्ति, प्रकृतिनियमान् अपि नियमानां पालनमपि कुर्वन्ति, ते उत्तमजनाः सन्ति। अन्ये ये जनाः प्रकृतेः नियमानां न पालनं न कुर्वन्ति अथवा साधनां न कुर्वन्ति इति द्वितीयस्तरे, तृतीयस्तरे, चतुर्थस्तरे ये जनाः सन्ति ते जनाः पशवः सन्ति। किमर्थं पशवः सन्ति इति चेत् तेषु सामर्थ्यं वर्तते, स्वतन्त्र इच्छा वर्तते, परन्तु तस्य पालनं न कुर्वन्ति, मानवस्य चयनं न कुर्वन्ति, मानवधर्मस्य चयनं न कुर्वन्ति इति कृत्वा ते अधमाः सन्ति, ते पशवः एव सन्ति। तर्हि परमात्मनः लक्ष्यं किम् अस्ति, तत्र परमात्मनः लीलायां तस्य लक्ष्यं किम् अस्ति इति चेत् प्रतिसञ्चारधारायाम् अस्माकम् अग्रगतिः भवतु, परमात्मनि लयः अपि भवतु इति एव परमात्मनः इच्छा अस्ति। तत्र उत्तमजनाः तदनुगुणं प्रयासं कुर्वन्ति। केवलं ते एव जनाः परमात्मनः इच्छां पूरयन्ति, अन्ये जनाः अत्र एव पशुजीवनस्य पालनं कुर्वन्तः भवन्ति, तेषाम् अग्रगतिः न भवति। ते तु पशुभ्यः अपि अधमाः सन्ति। तर्हि इदानीं इतः अग्रे अस्माभिः गन्तव्यं। तर्हि क्षणमहं शेर् करोमि। दृश्यते वा मम स्क्रीन्? दृश्यते भगिनि। क्षम्यताम्। ततः अस्तु, किं सरला भगिनी पठति वा? कर्मणां प्रतिक्रिया कर्मफलानि अनुभोक्तव्याः भवन्ति इति पूर्व अध्याये दर्शितमासीत्। न कश्चित् तेषाम् अनुभवात् मुक्तः भवति। स्वस्य कर्मणां क्रियाः स्वयमेव अनुभोक्तव्याः भवन्ति। अनेके सन्ति ये अस्याः प्रतिक्रियायाः कर्मफलानां दुःखात् पलायनस्य अभिप्रायेण विविधाः पद्धतिः प्रयतन्ते। तेषां प्रयत्नाः पद्धतयः च कियत्पर्यन्तं युक्तिपूर्वकाः तर्काधारिताः च सन्ति, अपि च प्रतिक्रियानुभवात् कर्मफलात् पलायितुं ते सफलाः भवितुम् अर्हन्ति वा इति अधः चर्च्यते। इति वयं गतसप्ताहे कृतवन्तः भगिनि। इति यत् कर्मणः सन्ति तेषां फलानि यः जीव करोति सः एव तस्य कर्मफलानि अपि भोक्ते। किन्तु कोऽपि यदि प्रयासं करोति, यथा ज्योतिषं प्रति गच्छति या पुरोहितं प्रति का पूजा कारयात् पूजां करोति वा इति कर्मफलानां तेषां प्रभावः इति न भवेत् तस्य जीवने, तो इति किमपि ये युक्तः तस्य कृते सः धारयति इत्यस्य किं फलं भवेत् इति वक्तुं न शक्नुमः, किन्तु कर्मफल तस्मै एव भोक्तव्यं भवति इति अस्ति।
हा इदं परिचय अयं परिचयः न कृतः भगिनि गतवर्गे पूर्व मया दृष्टं न अहमेव चर्चित अन्तिमं पठितवती वा ओके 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 मया दृष्टं तथा तत्र नासीत् रेकार्डिङ्ग् मध्ये ओके यत्किमपि भवतु तर्हि अत्र अयं विषयः तु महान् विषयः अस्ति इत्युक्ते जनाः तत्र बहु किमपि कुर्वन्ति तत्र कर्मफलानि यत्किमपि कार्यं वयं कुर्मः तस्य तु प्रतिक्रिया अवश्यं भवति कर्मफलम् अवश्यं भवति तर्हि तदेव तत्र प्रकृतेः नियमः अस्ति यत् कार्यं कुर्मः पुण्यं वा पापं वा भवतु तस्य तत् कर्मफलं भवति खलु तर्हि कर्मफलस्य निवारणं कदापि न शक्यते परन्तु निवारणार्थं तत्र यदि पापं कृतं तस्मात् यद् दुःखम् आयाति तस्मात् पलायितुम् इच्छन्ति जनाः कोऽपि दुःखं न इच्छति सर्वे सुखमेव इच्छन्ति कोऽपि दुःखं न इच्छन्ति दुःखस्य निवारणार्थं जनाः यतन्ते तदर्थं प्रयासं कुर्वन्ति ज्योतिषस्य पार्श्वे गच्छन्ति हस्तं प्रदर्शयन्ति अथवा तत्र अङ्गुलीयकं धारयन्ति यत्र पाषाणखण्डाः भवन्ति जेम् स्टोन्स् यत्किमपि भवन्ति अमूल्य पाषाणखण्डाः भवन्ति तत्सर्वं धारयन्ति किमर्थं धारयन्ति इति चेत् कुप्रभावात् मुक्तिं प्राप्तुमेव तत्र कर्मफलात् पलायितुम् इच्छन्ति ते अस्तु तर्हि किञ्चित् अग्रे गच्छामः भगिनि न दृश्यते सुचित्रा भगिनी दृश्यते ग्रहशान्तिद्वारा वा ग्रहशान्तिद्वारा नक्षत्राणां प्रभाव निष्प्रभावीकृत्य अपि च पश्चात्तापार्थं प्रायश्चित्तार्थं बलिदानस्य संस्कारैः स्वकर्मणा परिणामात् पलायितुं समर्थाः इति बहवः मन्यन्ते अयं विश्वासः सम्यक् नास्ति यतः प्रकृतिनियमानुसारं प्रत्येकं कर्मणः प्रतिक्रिया अनुसरति एव प्रतिक्रियाभिः मनः स्वस्य सामान्यतावस्थां पुनः प्राप्नुयात् प्रकृतेः अयं नियमः अस्ति इमं नियमं न कश्चित् परित्यक्तुं शक्नोति परन्तु प्रतिक्रियाणां वेगस्य त्वरितगतिः वा मन्दगतिः वा सम्भवति येन मनः पुनः सामान्यतां प्राप्नुयात् यथा उदाहरणत्वेन याः प्रतिक्रियाः एकमासं यावत् स्वीकुर्वन्ति पुनः मनसि सामान्यताम् आनयितुं ताः तन्त्रस्य सहायेन प्रतिक्रियावेगं त्वरयित्वा अथवा मन्दं कृत्वा एकस्मिन् दिने अथवा वर्षे सम्पन्नाः भवेयुः परन्तु तस्याः प्रतिक्रियायाः सर्वथा निराकरणं कदापि न सम्भवति कश्चन 100 रूप्यकाणि ऋणं स्वीकरोति मासाभ्यन्तरे तदेव धनं तेन प्रतिदातव्यम् इति प्रतिबन्धः वर्तते धनस्य प्रत्यार्पणस्य नियमं त्यक्त्वा एकवर्षं वा वर्षद्वयं वा ऋणस्य अवधि वर्षे वर्धयितुं ऋणदातारं प्रेरयितुं शक्यते धनस्य प्रत्यर्पणस्य अवधिं विस्तारयितुं शक्यते परन्तु धनस्य प्रत्यार्पणात् पलायितुं न शक्यते तथैव तस्याः व्यक्तेः लेखायां 51 रूप्यकाणां ऋणं भवति सा व्यक्तिः ऋणस्य नियमानुसारं प्रत्येकं दिने 5 रूप्यकाणां पर्यन्तम् एकस्मिन् मासे सर्वं धनं व्ययीकर्तुं शक्नोति सा व्यक्तिः सर्वाणि 51 रूप्यकाणि एकस्मिन् दिने व्ययितुम् अर्हति अथवा मूलनियमम् अनुसृत्य धनं व्ययितुम् एकमासपर्यन्तं स्वीकर्तुं शक्नोति धनं केवलं निक्षेपकेन एव उपयुज्यते
किं वा सः एकस्मिन् दिने वा मासे वा करोति। अत्र अस्ति कर्मणा प्रभावः कथं भवति इति। यदा जनाः चिन्तयन्ति किमपि तत्र ग्रहदोषः अस्ति वा एतादृशं चिन्तयित्वा ज्योतिषं समीपं गत्वा तत्र प्रायश्चितं वा तत्र परिहारार्थं कानिचन कर्माणि कुर्वन्ति। तस्मिन् कर्मणि कदाचित् बलिदानम् अपि भवति। निरीह जन्तूनां बलिदानं कृत्वा स्वकर्मणां परिणामात् पलायितुं शक्यते इति चिन्तयन्ति, परन्तु तद् विश्वासः सम्यक् नास्ति, तत् सत्यं न वर्तते। तत्र तु प्रकृतेः नियमः अस्ति, यत् कर्मणि वयं यत् किमपि कुर्मः तस्य कर्मस्य फलम् अनुसरति एव। यदा दिवारात्रौ अनुसरति तादृशमेव प्रतिक्रिया निश्चितरूपेण वर्तते। प्रतिक्रियायाः किमस्ति, प्रतिक्रियां कदापि चित् स्थगयितुं न शक्यते। यदा किमपि कर्मं जायते तत्र एकः विकारः भवति, तत्र पुनः तद्विकारस्य सामान्यरूपं वर्तते एव, अतः प्रतिक्रियारूपेण तद् अनुभोक्तव्यं। प्रकृतेः नियमः एव तत्र एतस्मात् कोऽपि पलायितुं न शक्यते, परन्तु जनाः तु प्रयासं कुर्वन् सन्ति। ततः वयं चिन्तयामः एतादृशपरिहारस्य अतः किमपि फलं नास्ति वा? फलम् एकमेव अस्ति, तत्र गतिः, तद् परिणामस्य वा प्रतिक्रियाणां प्रभावस्य गतिः एव किञ्चित् मन्दं कर्तुं वा शक्यते अथवा किञ्चित् वर्धयितुं शक्यते, तदेव कर्तुं शक्यते। अत्र उदाहरणः अपि वर्तते। अस्मात् कोऽपि जनः 100 रूप्यकाणि ऋणं स्वीकरोति, तद् एकस्मिन् मासे एव तस्य तद् ऋणस्य मुक्तिं भवतु इति चिन्तयित्वा पुनः ददाति चेत् तत् ऋणस्य मुक्तिः भवति। अन्यथा तु सः वर्षपर्यन्तमपि तद् किञ्चित् किञ्चित् दत्वा तस्य अपि ऋणस्य अवधिः एव वर्धयितुं शक्यते, न तु ऋणात् तु किमस्ति पलायितुं न शक्यते। प्रतिदानं तु कर्तव्यमेव। अतः धनस्य प्रत्यार्पणं तु भवति एव, तत्र कोऽपि पलायनस्य मार्गः नास्ति। तत्र तादृशमेव अन्य अपि उदाहरणमस्ति। कस्यचित् जनस्य समीपे 150 रूप्यकाणि सन्ति चेत् सः एकस्मिन् दिने एव तस्य व्ययं कर्तुं शक्यते, अन्यथा तु एकमासपर्यन्तमपि किञ्चित् किञ्चित् स्वीकृत्य व्ययं कर्तुं शक्यते। तत्तु केवलम् अत्र पश्यामः चेत् केवलम् अवधि यदस्ति, कियत् दिनानि, तदेव सः वर्धयितुं वा अथवा कर्तयितुं शक्यते, परन्तु तस्मात् सम्पूर्णरूपेण किमपि कर्मफलं न अनुभूत्य अग्रे गन्तुं न शक्यते। यत्किमपि भवतु वा, यत्किमपि प्रायश्चितं वा प्रत्याहारः वा यत्किमपि भवतु, परन्तु कर्मस्य फलम् अनुभोक्तव्यमेव। तदेव भगिनि। सम्यक् भगिनि, समीचीनं समीचीनम् इति अत्र अस्ति। तत्र प्रकृतेः नियमानुगुणं यत् कर्म कुर्मः तस्य प्रतिक्रिया अवश्यमेव भवति। यथा अस्माभिः पूर्वमपि उदाहरणरूपेण दृष्टं खलु, भगिनी अपि उक्तवती, यथा अस्माकं मनः जतुकन्दुकमिव अस्ति। तत्र यत् कर्म वयं कुर्मः तत्र कन्दुके डिप्रेशन् भवति, तर्हि प्रतिक्रियाद्वारा तत्र पुनः कन्दुकं पूर्व अवस्थां प्राप्नोति। एवमेव अस्माकं मनः अपि एवं चिन्तयितुं शक्नुमः उपमारूपेण। तर्हि यत् कर्म कुर्मः तर्हि मनसि काचित् विकृतिः भवति, तर्हि पूर्व अवस्था प्राप्तव्या चेत् तदर्थं कर्मफलम् अस्माभिः अनुभोक्तव्यं। तस्य निवारणं कदापि न शक्यते। तर्हि तन्त्रस्य द्वारा अथवा अन्यमार्गेण कर्मफलं
इदानीं मया भोक्तव्यम् इति चेत् तद् किञ्चित् कालानन्तरम् अहं भोक्तुं शक्नोमि तन्त्रद्वारा, परन्तु सम्पूर्णतया कर्मफलस्य निवारणं न शक्यते, तत् कदापि न शक्यते। येन कर्म कृतं तेन अनुभोक्तव्यम् एव। किमर्थम् एवम् अस्ति इति चेत् परमपुरुषः अस्माकं कल्याणमेव इच्छति, अस्माकं हितकारी अस्ति, कल्याणकारी अस्ति परमपुरुषः। अस्माकं हानिः भवतु इति तस्य इच्छा नास्ति। तर्हि अनेन मार्गेण, पुण्यपापमार्गेण जनाः तत्र अवगच्छन्ति किम् उचितं कृतं किम् अनुचितं कृतम् इति अवगच्छन्ति। तत्र अग्रगतिं प्राप्तुं ते प्रयासं कुर्वन्ति। यद् मया पूर्वं कृतं तद् अनुचितम् अस्ति, तथा मया न कर्तव्यं, तदर्थं मया इदानीं तत्र कर्मफलम् अनुभवामि इति तादृशविचारः बहुधा भवति मनुष्येषु। तर्हि तत्र परमपुरुषस्य दृष्ट्या अस्माकं हानिः भवतु इति नास्ति, तत्र अस्माकं कल्याणमेव सः अपि इच्छति। तर्हि यत्किमपि आयाति, कर्मफलमपि आयाति, पापं कृतं चेत् अनुभोक्तव्यमेव। तत्र तेन एव अस्माकम् अग्रगतिः भवति, मनः पूर्वावस्थां प्राप्नोति, अग्रगतिः भवति। एतादृश भिन्नमार्गेण न कोऽपि लाभः अस्ति, सम्पूर्णतया निवारणमपि न शक्यते खलु। अस्तु भगिनी स्वीकरोति वा, सरला भगिनी? यथा पूर्वोक्ताभ्याम् उदाहरणाभ्यां तान्त्रिकाभ्यासानां साहाय्येन प्रतिक्रियायाः अनुभवस्य दशां परिवर्तयितुं शक्यते, परन्तु प्रतिक्रियायाः अनुभव अथवा भाग्यं निवारयितुं न शक्यते। कर्मफलं स्वस्य कर्मणां प्रतिक्रियाः व्यक्तिना अनुभोक्तव्याः भवन्ति। यथा सम्भवं केवलं प्रतिक्रियाणां वेगः मन्दं कृत्वा अथवा त्वरयित्वा एकस्मिन् समये दुःखस्य तीव्रता न्यूनीकर्तुं वा वर्धयितुं वा शक्यते। सम्भवति यत् अधर्मणस्य कृते एकस्मिन् समये शतरूप्यकाणां प्रत्यर्पणस्य नियमः अतिक्लिष्टः भवितुम् अर्हति। तेन अथवा तया महती मानसिकपीडा अनुभोक्तव्या, परन्तु यदि समाना राशिः अनेकेषु लघुभागेषु प्रत्यर्प्यति तर्हि ऋणिना सर्वथा पीडा न अनुभूयते। एवं तान्त्रिकाभ्यासानां साहाय्येन दुःखस्य अवधिः वर्धते, तस्य परिणामे एव दुःखस्य तीव्रता न अनुभूयते। तथा च ग्रहशान्तिकारणात् अर्थात् नक्षत्राणां प्रभावं निष्प्रभावीकृत्य प्रतिक्रियाणां कर्मफलानाम् अनुभवः परिहृतः अथवा निरुद्धः इति केनचित् दोषपूर्ण निष्कर्षः क्रियते। यथा उदाहरणत्वेन यदि कस्यचित् पुरुषस्य भविष्यत्कालस्य विषये पठित्वा तेन बाहुभङ्गस्य मानसिकं दुःखं सोढव्यं भवति अति ज्ञायते, तर्हि ग्रहशान्ति साहाय्येन बाहुभङ्ग निवारयितुं शक्यते, परन्तु मानसिकदुःखस्य मात्रां परिवर्तयितुम् अथवा दूरीकर्तुं न शक्यते। घटनानां संख्यायाः कारणेन बाधा दीर्घकालं यावत् अधोभागे प्रसारितुं शक्यते स्म। यथा उदाहरणत्वेन पुरुषस्य हस्तः भिन्नः स्यात्, पश्चात् सः वा सा रुग्णाः भवेत्, सा व्यक्ति भागेषु तावत् कालं दुःखम् अनुभवति यावत् बाहुभङ्गात् सा भाग्यवशात् मानसिकदुःखं प्राप्स्यति। तस्य दुःखस्य मात्रायाः समानं न भवति। अस्माकं पूर्व उदाहरणं प्रति गच्छामः चेत् अस्य अर्थः भवति यत् शतरूप्यकाणां ऋणी स्वस्य ऋणम् अल्पभागेषु तावत् कालं प्रत्यर्पणीयं यावत् तेन पूर्णशतं न परिशोधयति। अत्र 100 रूप्यकाणां ऋणस्य प्रत्यर्पणं बाहुभङ्गात् जायमानस्य मानसिकदुःखस्य प्रतिनिधिः अस्ति। ऋणम् एकेन भागेन समापनीयम् आसीत्, परन्तु अर्धमणस्य चाटुवचनेन
संकल्पेन च अर्थात नक्षत्राणां प्रभावं निष्प्रभावीकृत्य ग्रहशान्तिद्वारा ऋणं लघुभागेन प्रत्यर्पितं भवति। अतः शतरूप्यकाणां प्रत्यर्पणं पूर्णं न भवति इति कारणेन प्रत्यर्पणं निरन्तरं कर्तव्यं भविष्यति। अस्तु, अत्र यथा पूर्वस्मिन् परिच्छेदे वयं पठितवन्तः तत्र अत्रापि अन्य उदाहरणं दत्वा इति अस्ति। प्रत्येकमनुष्य ये जीवने दुःखम् आगच्छति तो इति यत् प्राप्नोति तस्य कर्मफलस्य एव कर्मफलकृते भवति। कारणं कि यत् कर्म भवति तस्य कर्मफल अपि तस्मै एव भोक्तव्यं भवति। किन्तु यदि सः दुःखं न इच्छति इति सोढुं न शक्यते तो अन्य रीत्या युक्तानि सः स्वीकरोति। यथा ज्योतिषं प्रति गन्तव्यं, किं करणीयं वा, पूजा कीदृशी पूजा कर्तव्यं वा, किं नक्षत्रं कस्मिन् काले कुत्र अस्ति तत्र प्रति किं बलिदानं इति कर्तव्यं, दानं दातव्यम् इति। सो बहवः प्रयासः करोति, किन्तु सः इति न अवगच्छति कि यत् कर्मफलं तस्मै एव भोक्तव्यं भवति। तस्य किमपि कर्तुम् अपि तस्य प्रभावः न गच्छति। केवलं मन्दं भवितुं शक्नोति, न्यूनं तस्य प्रभावः न्यूनं भवितुं शक्नोति, किन्तु एकं भवितुं शक्नोति, तस्य सहनं शक्ति आगच्छति एतत् कृत्वा। किन्तु यत् भागस्य कर्मफलस्य प्रभावः अस्ति तत् एव भोक्तव्यम् अस्ति। उदाहरणम् अस्ति यथा न केवलं शारीरिकपीडा वा मानसिकपीडा अपि भवितुं शक्नोति। यदि पूर्वस्मिन् परिच्छेदे वयं दृष्टवन्तः, ऋणं स्वीकरोति, तस्य प्रति अवधिम् अस्ति कियत् पर्यन्तं तद् प्रतिदातव्यम् इति अस्ति। किन्तु सः इति किमपि कारणेन न दातुं शक्नोति, पूर्णतया ऋणं न प्रतिदायति, तेन न प्रतिदीयते। तो तस्य प्रभावः किं भवति? प्रायः अस्मिन् जीवने, आगामी जीवने दुःखम् आगच्छति। उदाहरणमस्ति, अत्र बाहुभङ्गं भवितुं शक्नोति। न केवलं शारीरिकपीडा अस्ति, किन्तु तस्य सह अपि तेन सह मानसिकपीडा अपि भवितुं शक्नोति। तो इति सः मनुष्य इति न अवगच्छति कि यत् अहम् इदानीं दुःखं प्राप्नोमि इति मम जन्मनि ये कर्माणि भवति तस्य फलानां प्रभावः कृते अस्ति। तो यत् इदानीं प्रारब्ध यत् अस्ति, अद्य प्रारब्ध यत् अस्ति स कर्माणां फलम् अस्ति। यदि श्वः यत् भवति, आगामी जन्मनि भवति यत् अद्य अहं करोमि वा यत् पूर्वं मया कृतं तस्य फलं मया भोक्तव्यं भवति इति अस्ति प्रकृतेः नियमः। तो इति
कदापि सः तस्य कर्मफलतीव्रता आगच्छति या कदापि शनैः शनैः आगच्छति इति कियत् कालं पर्यन्तं प्रतिचलति इति यत् कर्मफलस्य अवधि अस्ति तावत् पर्यन्तम् इति प्रचलति इति किञ्चित् सम्यक् भगिनी, सम्यक् अस्ति इति अत्र अधिकं मया वक्तव्यमिति नास्ति, भवन्तः अवगच्छन्ति एव। अत्र कर्मफलम् अनुभोक्तव्यम् एव, तस्य वेगः तत्र तान्त्रिकमाध्यमेन वेगः भिन्नः भवितुम् अर्हति, परन्तु सम्पूर्णफलं कर्मफलम् अस्माभिः अनुभोक्तव्यम् एव इत्येव तत्र वार्ता। तत्र वेगस्य परिवर्तनं भवितुम् अर्हति, परन्तु सम्पूर्णकर्मफलस्य निवारणं न भवितुम् अर्हति इत्येव विषयः अस्ति अत्र। ओके, भगिनी सुचित्रा भगिनी स्वीकरोति वा अन्तिमम्? आं भगिनि। भाग्यवशात् एतत् जातं वा? एतदेव खलु? आम्। अस्मात् यथा ग्रहशान्तेः सहायेन प्रतिक्रियाणाम् अनुभव अवधेः वर्धनं सम्भवति, तथा अस्याः प्रतिक्रियाणाम् अनुभव अवधेः न्यूनीकरणमपि सम्भवति। यथा उदाहरणत्वेन केचन जनाः प्रतिक्रियाणाम् अनुभवस्य पद्धतिं परिवर्तयितुं भिन्नानि शीलानि यथा नीलमण्यादीनि धारयन्ति। सम्भवति यत् एतेन कश्चन धनभाग्ययोगे पुरस्कारं प्राप्य भाग्यं प्राप्नुयात्, अथवा स्वस्य नियोगे पदोन्नतिं प्राप्तुं शक्नोति। अनेन जनानां विश्वासः भवति यत् एतत् सर्वं ग्रहशान्तिकारणात् अभवत् इति, परन्तु वस्तुतः तथा नास्ति। भाग्यम् अथवा स्वस्य कर्मणां परिणामस्य अनुभवस्य परिमाणं न परिवर्तयितुं न च निवारयितुं शक्यते। परेषां सुखप्रदानि कर्माणि स्वस्य कृते समानपरिमाणे मानसिकरूपेण सुखं जनयन्ति इति पूर्वं व्याख्यातम्। सुखस्य आनन्दस्य च अनुभवस्य परिमाणं परिवर्तयितुं न शक्यते, केवलं तस्य सुखस्य आनन्दस्य च अनुधावय आवश्यकः समयः वर्धयितुं न्यूनीकर्तुं न शक्यते। पुनः 150 रूप्यक निक्षेपस्य उदाहरणं गृहीत्वा वयं पश्यामः। मासे प्रतिदिनं 5 रूप्यकाणां मूल्येन व्ययितुम् अभिप्रेतं यत् धनं तद् एकस्मिन् दिने व्ययस्य अवधिं लघ्वीकृत्य मासस्य शेषाणां 29 दिनानां कृते किमपि अत्यक्त्वा व्ययीकर्तुं शक्यते। ग्रहशान्तिद्वारा भाग्यपरिवर्तनस्य सदृशम् अस्ति। यथा उदाहरणत्वेन कश्चन पुरुषः 1000 रूप्यकाणि धनभाग्ययोगेन पुरस्काररूपेण नीलरत्नस्य प्रभावात् प्राप्नोति। एतद् धनं तु तस्य पुरुषस्य एव धनम् अस्ति, यत् दीर्घकालं यावत् लघुभागेषु प्राप्तुं निर्धारितम् आसीत्। एतद् धनम् एकस्मिन् भागे प्राप्यते, शेषभागेषु किमपि न। किञ्चित् अधो अस्ति, शेषभागेषु किमपि न अवशिष्यते। सद्यः एव महतीं राशिं प्राप्य कश्चन विश्वासं करोति यत् ग्रहशान्त्या अथवा नीलरत्नस्य धारणेन भाग्यं परिवर्तितम् इति। अत्र यद् विषयः अस्ति कर्मफलस्य प्रभावः, कर्मस्य प्रभावः कर्मफलः अनुभोक्तव्यः इति, तत्र
यदा जनानां विश्वासमस्ति ज्योतिषं प्रति गत्वा किमपि कश्चन मणिं धारयित्वा नवरत्नं वा यत्किमपि मणिं धारयित्वा तत्र भाग्यस्य परिवर्तनं भवति, कर्मफलस्य किमस्ति प्रभावः न वर्तते इति चिन्तयन्ति जनाः। परन्तु तादृशं नास्ति। प्रायेण तत्र केवलं यद् कर्मफलस्य प्रभावः वर्तते तस्य अवधिः एव वयं न्यूनीकर्तुं वा अथवा वर्धयितुं वा शक्यते। कर्मफलस्य सम्पूर्णतया निवारणं न भवति। यदा उदाहरणरूपेण अस्ति कश्चन जनस्य किमस्ति धनलाभ इति भाग्यः वर्तते, अतः एतद् मणिं स्वीकृत्य एव तस्य धनस्य लाभः भवति, एतादृशं नास्ति। प्रायः तस्य कर्मफलम् अनुसारेण लघु परिमाणेन प्रतिदिनं किञ्चित् किञ्चित् धनं प्राप्य अपि तस्य धनप्राप्तिः अस्ति एव, परन्तु कोऽपि तस्मिन् विषये न चिन्तयन्ति। एकस्मिन् दिने एव बहु अनेकानि धनं प्राप्तं, यदा आङ्ग्लभाषायाम् अस्ति लाटरी, तादृशं कश्चन प्रभावेन एकस्मिन् दिने एव सहस्ररूप्यकाणि प्राप्नुवन्ति चेत् ते चिन्तयन्ति एतत् केवलम् अत्र तत् तन्त्रं वा धारयित्वा वा मणि किमपि अङ्गुलीकं तद् धारयित्वा एव एतादृशं मया धनं प्राप्तम् इति चिन्तयन्ति, परन्तु तादृशं नास्ति। तत्र तस्य पुरुषस्य लघुभागेषु तु धनं प्राप्तिः आसीत् पूर्वं, परन्तु सः तत्र तस्य वेगस्य एव परिवर्तनम् अभवत्। इदानीं सः एकस्मिन् दिने एव अनेका सहस्रकाणि रूप्यकाणि प्राप्तं, परन्तु अन्ते अन्य किमपि न अस्ति। अतः यदस्ति अस्माकं कर्मफलं भोक्तव्यम् एव। कोऽपि मणिधारणेन वा अङ्गुलीकं धारणेन तादृश कर्मफलस्य किमपि परिवर्तनं न भवति। तदेव खलु। आम्, सम्यक् सम्यक् भगिनि, समीचीनमस्ति। इत्युक्ते अन्ततो गत्वा किम् अस्ति इति चेत् समयस्य व्ययः धनस्य व्ययः न कर्तव्यः एतेषु मार्गेषु, अनेन न कोऽपि लाभः। अन्ततो गत्वा कर्मफलस्य भोगः कर्तव्यः। कर्मफलस्य भोगेन अस्माकम् अग्रगतिः भवति, तर्हि अग्रगतिः शीघ्रं भवतु खलु। किमर्थं तस्य निवारणार्थं प्रयासः? तर्हि यद् भोक्तव्यं तद् भोक्तव्यमेव, तस्य निवारणं न शक्यते, तर्हि किमर्थम् एतादृशमार्गः इति अत्र अस्ति। अस्तु, अत्र स्थगनं कुर्मः वा? आं भगिनि। अस्तु, तर्हि धन्यवादः, नमस्कारः। धन्यवादः। नमस्कारः। धन्यवादः।